विविधान् गुल्मान् तस्य रक्षः पदेर्गृहे राक्षसांश्च महाकायान् नानाप्राणोद्यतान् रक्तान् श्वेतान् सिदांश्चैव हरींश्चापि महाजवान् कुलीनान् रूपसम्पन्नान् गजान् परगजारुडान् निष्ठितान् जलशिक्षायाम् ऐरावतसमान् युधि निहन्त्रोन् परसैन्यानाम् गृहे तस्मिन् ददर्शसः शरदश्च यथा मेघान् स्रवतश्च यथा गिरीन् मेघस्तनितनिर्घोषान् दुर्धर्षान् समरे बलैः सहस्रं वाहिनीस्तत्र जाम्बोनरपरिष्कृताः हेमजालपरिच्छन्नाः तरुणादित्यसन्निभाः यदा गृहाणि चित्राणि चित्रशालागृहाणि च क्रीडागृहाणि चान्यानि दारुपर्वतकानपि कामस्य गृहकं रम्यं दिवामहकमेव च ददर्शराक्षसेन्द्रस्य रावणस्य निवेशने समन्दरगिरिप्रख्यं मयूरस्थानसङ्कुलं धरेष्टिभिराकीर्णं ददर्श भवनोत्तमम् अनेकरत्नसङ्कीर्णं निधिजालं समन्ततः धीरनिष्ठितकान्तं गृहं भोगमते दिव अर्चिभिश्चापि रत्नानां तेजसा रावणस्य च विरराजाततत्त्वे स्म रश्मिमानिवरश्मिभिः जाम्बूनमयान्येव शयनान्यासनानि च भाजनानि च मुख्यानि ददर्श हरियूथवः